अध शुक्लयजुर्वेदीय काण्वशाः बृहदारण्यक उपनिषत् प्रथमकाण्डं मधुकाण्डं द्वितीयोऽध्यायं ब्रह्मविद्याप्रकरणं तृतीयब्राह्मणं मूर्तामूर्तब्राह्मणम्। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासंवृताय कर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि। ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। द्वे भाव ब्रह्मणो रूपे मूर्तं च एवम् अमूर्तं च मर्त्यं च अमृतं च स्थितं च यच्च सच्च त्यच्च। तद् एतत् मूर्तं यद् अन्यद् वायो च अन्तरिक्षं च एतत् मर्त्यम् एतत् स्थितम् एतत् सत् तस्य एतस्य मूर्तस्य एतस्य मर्त्यस्य एतस्य स्थितस्य एतस्य सत् एष रसः य एष तपति सदो हि एष रसः। अध अमूर्तं वायुं च अन्तरिक्षं च एतत् अमृतम् एतत् यत् एतत् यत् तस्य एतस्य अमूर्तस्य एतस्य अमृतस्य एतस्य यतः एतस्य त्यस एषः रसोय एषः एतस्मिन् मण्डले पुरुषस्य यस्य हि एषः रसः इति अधिदैवतम्। अध अध्यात्मम् इदमेव मूर्तं यद् अन्यद् प्राणाच्च यच्च अयम् अन्धरात्मन् आकाशः एतन्मर्त्यम् एतत् स्थितम् एतत् सत् तस्य एतस्य मूर्तस्य एतस्य मर्त्यस्य एतस्य स्थितस्य एतस्य सतः एष रसः यच्चक्षुः सत हि एष रसः। अध अमूर्तं प्राणाच्च यच्च अयम् अन्धरात्मन् आकाशः एतत् अमृतम् एतत् यत् एतत् यत् तस्य एतस्य अमूर्तस्य एतस्य अमृतस्य एतस्य यतः एतस्य त्यस्य एष रसः। योऽयं दक्षिणः अक्षन् पुरुषः यस्य हि एष रसः तस्य हि एतस्य पुरुषस्य रूपं यथा महारजनं वासः यथा पाण्ड्वाविकं यथा इन्द्रगोपः यथा अग्न्यर्चिः यथा पुण्डरीकं यथा सकृद्विद्युतं सकृद्विद्युत् एव हवा अस्य श्रीः भवति य एवं वेद। अधाद आदेशः नेति नेति न हि एतस्माद् इति न इति अन्यत् परम् अस्ति। अध नामधेयं सत्यस्य सत्यमिति प्राणा वै सत्यं तेषाम् एष सत्यम्। ॐ शान्ति शान्ति शान्तिः। द्वितीयोऽध्यायं तृतीयब्राह्मणं मूर्तामूर्तब्राह्मणं समाप्तम्। ॐ नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः।